श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं तृतीयोऽध्यायः ऋतुचर्याध्यायः। श्लोकः। तुषारक्षारसौहित्यदधितैलवसातपान् तीक्ष्णमध्यदिवा स्वप्नापुरोवातान् परित्यजेत्। समासः। तुषारः च क्षारः च सौहित्यं च दधिः च तैलं च वसा च आतपः च तान् तुषारक्षारसौहित्यदधितैलवसातपान् तीक्ष्णाः च ते मध्यदिवास्वप्नपुरोवाताः तान् तीक्ष्णमध्यदिवास्वप्नपुरोवातान्। मध्यं च दिवास्वप्नं च पुरोवातः च मध्यदिवास्वप्नपुरोवाताः। संधि इनसाइड समासः। वसा प्लस आतपान् वसातपान् सवर्णदीर्घसन्धि अकः सवर्णे दीर्घः। अन्तर्लिङ्गविभक्तिवचनानि। तुषारक्षारसौहित्यदधितैलवसातपान् अकारान्तपुल्लिङ्ग द्वितीया विभक्ति बहुवचनम्। तीक्ष्णमध्यदिवास्वप्नपुरोवातान् अकारान्तपुल्लिङ्ग द्वितीया विभक्ति बहुवचनम्। पदार्थः। तुषारक्षारसौहित्यदधितैलवसातपान् dew, alkaline, excessive consumption of food, curd, sesame oil, meat juice and sun's heat. तीक्ष्णमध्यदिवास्वप्नपुरोवातान् the sharp toxic liquor, day sleep and eastern winds. परित्यजेत् avoid. अन्वयः। तुषारक्षारसौहित्यदधितैलवसातपान् तीक्ष्णमद्यादिवास्वप्नपुरोवातान् च परित्यजेत्। अर्थः। One should avoid dew, alkaline, excessive consumption of food, curd, sesame oil, meat juice and sun's heat, as well as the sharp toxic liquor, day sleep and eastern winds. धन्यवादः।